नमो हृदयाय च निवेश्याय नमः पागुं सव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमः लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्याय च नमः पण्याय च प्रणसिद्ध्याय च नमः पगुरमानाय च विघ्नदे च नमः अख्यदे च प्रकृतदे च नमो वक्यर्येभ्यो देवानागं हृदयेभ्यो नमो विच्छेदयेभ्यो नमो विचिन्भक्तेभ्यो नमः आनिर्हतेभ्यो नमः आमिभक्तेभ्यः द्रापे अंधसस्पदे दरिद्रं नीललोहिता येषां पुरुषाणाम् येषां पशूनां मा भेद्मानोमो येषां किञ्चानामवतु याते रुद्रशिवा तनुशिवा विश्वाहवेशयी शिवा रुद्रस्य भेषयी तया नो मृडजीवसे इमागं रुद्राय तपसे कमर्दिने क्षेद्वीराय प्रभरामहे मतिं यथा नः समसद्वपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन् अनातरम् मृडो नो रुद्रोतरो मयस्कृति क्षेद्वीराय नमसा विधेमते इच्छञ्च योश्चमनुराय जयपितः ततश्यामतवरुद्रप्रणीतौ मानो महात्तमतमानोद्भगं मान उक्षन्तमतमान उक्षितं मानवदेः पितरं मातमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतरे मान आयुषमाणो घोषमाणो अश्वेशुरीरिषः वीरार्माणो रुद्रवामितोपदीर्हविष्पन्तो नमसा विधेमते आरात्ते गोघ्नतपूरुषग्ने क्षेत्वीराय सुम्नमस्मेते अस्तु रक्षाजनो अतिचरेव ब्रूः यथा च नः शर्म इच्छद्विवरः स्तुहि श्रतं गर्तसदं युवानं मृगन्न भीममुपहत्रमुग्रम् वृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मिन्नेव बन्तु सेनाः परिणो रुद्रस्य हेतिर्वणक्तपरित्वेषस्य दुर्मतरघायोः अवस्थिरामगवद्भ्यस्तनश्वमेध्वस्तोकाय तणायाय मृडया मेढुष्टमस्य पतमस्यो नः सुमना भव परमे वृक्ष आयुधं निधाय कृत्यं वसान आचरते सहस्रगुं मुखाकृतिः सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वधन्वाणि तन्मसे अस्मिन् महत्यर्णवेऽन्तरिक्षे पवाधि नीलग्रीवाश्चिदिगण्ठा शर्वा अधः क्षमाचराः नीलग्रीवाश्चिदिगण्ठा दिवगुं रुद्रा उपश्रिताः ये उच्छेष षष्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु प्रपतो जनानु ये पथां पथिरक्षय ऐलभृदाय व्युदः ये तीर्थानि प्रचरन्ति श्रुकावन्तो निषङ्गिणः ये एतावन्तश्च भूयागं सश्च दिशो रुद्रावितस्थिरे तेषागं सहस्रयोजने वधन्वाणि तन्मसि वारिकवबन्धनान् मृत्योर्मुक्षी यमामृतातु यो रुद्रो अग्नो यो अक्षयो ओषधेषु रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु शान्ति शान्ति शान्तिः अग्नाविष्टो सजोषसेवामर्धन्तु वाङ्गिरः युम्नैर्वाजेभिरागतं वाजश्च मे प्रसवश्च मे प्रेदिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राबलञ्च म ओदश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनूश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोवंशि च मे शरीराणि च मे ज्येष्ठ्यं च मे शान्तिः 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 साम्ब परमेश्वराभ्यां नमः ॐ तत्संयोरावृणीमहे घातुं यज्ञाय गातुं यज्ञपतये दैवेश्वस्तिरस्तु नः स्वस्तिरमानुषेभ्यः ऊर्ध्वं च गातु भेषजं षण्णो अस्तु द्विपदे षञ्चतुष्पदे ॐ शान्तिः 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 सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स्वभूमिं विश्वतो वृत्वा अर्चतिष्ठत्तशाङ्गुलं पुरुष एवेदिगुं सर्वं यद्घोतं यश्च भव्यम् उदामृतत्वशेषानः यदन्नेनातिरोहति एतावानस्य महिमा अतोज्यायागुश्च पूरुषः पादोश्च विश्वाभूतानि त्रिपादशामृतं दिविः त्रिपादोर्ध्व